भाषारूपा बृहत्सेना भावा भावविवर्जिता। सुखाराध्या शुभकरी शोभना सुलभा गतिः। राजराजेश्वरी राज्यदायिनी राज्यवल्लभा। राजत्कृपा राजपीठ निवेशित निजाश्रितः। राज्यलक्ष्मी कोशनाथा चतुरङ्ग बलेश्वरी। साम्राज्यदायिनी सत्यसन्धा सागर मेखला। दीक्षिता दैत्यशमनी सर्वलोकवशङ्करी। सर्वार्थदात्री सावित्री सच्चिदानन्दरूपिणी। देशकाला परिच्छिन्ना सर्वगा सर्वमोहिनी। सरस्वती शास्त्रमयी गुहाम्बा गुह्यरूपिणी। सर्वोपाधि विनिर्मुक्ता सदा शिवपतिव्रता। सम्प्रदायेश्वरी साध्वी गुरुमण्डलरूपिणी। कुलोत्तीर्णा भगाराध्या माया मधुमती मही। गुणाम्बा गुह्यकाराध्या कोमलाङ्गी गुरुप्रिया। स्वतन्त्रा सर्वतन्त्रेशी दक्षिणामूर्तिरूपिणी। सनकादि समाराध्या शिवज्ञानप्रदायिनी। चित्कलानन्दकलिका प्रेमरूपा प्रियङ्करी। नाम पारायण प्रीता नन्दि विद्या नटेश्वरी। मिथ्या जगदधिष्ठाना मुक्तिदा मुक्तिरूपिणी। लास्य प्रिया लयकरी लज्जारम्भादिवन्दिता। भवदा वसुधा वृष्टिः पापारण्यदवानला। दौर्भाग्यतूलवातूला जराध्वान्तर विप्रभा। भाग्याब्धिचन्द्रिका भक्त चित्तकेकि घना घना। रोगपर्वत दम्भोणिर्मृत्युदारुकुठारिका। महेश्वरी महाकाली महाग्रासा महाशना। अपर्णा चण्डिका चण्डमुण्डा सुरनिषूदिनी। क्षराक्षरात्मिका सर्वलोकेशी विश्वधारिणी। त्रिवर्गधात्री सुभगा त्र्यम्बिका त्रिगुणात्मिका। स्वर्गापवर्गदा शुद्धा जपा पुष्पनिभाकृतिः। ओजोवती द्युतिधरा यज्ञरूपा प्रियव्रता। दुराराध्या दुराधर्षा पाटली कुसुमप्रिया। महती मेरुनिलया मन्दार कुसुमप्रिया। वीराराध्या विराड्रूपा विरजा विश्वतोमुखी। प्रत्यग्रूपा पराकाशा प्राणदा प्राणरूपिणी। मार्ताण्ड भैरवाराध्या मन्त्रिणी न्यस्तराजधूः। त्रिपुरेशी जयत्सेना निस्त्रैगुण्या परापरा। सत्यज्ञानानन्दरूपा सामरस्य परायणा। कपर्दिनी कलामाला कामधुक्कामरूपिणी। कलानिधिः काव्यकला रसज्ञा रससेवदिः। पुष्टा पुरातना पूजा पुष्करा पुष्करेक्षणा। परञ्ज्योतिः परन्धाम परमाणुः परात्परा। पाशहस्ता पाशहन्त्री परमन्त्रविभेदिनी। मूर्ता मूर्ता नित्यतृप्ता मुनिमानसहंसिका। सत्यव्रता सत्यरूपा सर्वान्तर्यामिनी सती। ब्रह्माणि ब्रह्मजननी बहुरूपा बुधार्चिता। प्रसवित्री प्रचण्डाज्ञा प्रतिष्ठा प्रकटाकृतिः। प्राणेश्वरी प्राणदात्री पञ्चाशत्पीठरूपिणी। विशृङ्खला विविक्तस्था वीरमाता वियत्प्रसूः। मुकुन्दा मुक्तिनिलया मूलविग्रहरूपिणी। भावज्ञा भवरोगघ्नी भवचक्रप्रवर्तिनी। छन्दस्सारा शास्त्रसारा मन्त्रसारा तलोदरी। उदारकीर्तिरुद्धाम वैभवा वर्णरूपिणी। जन्म मृत्युजरा तप्त जन विश्रान्तिदायिनी। सर्वोपनिषदुद्घुष्टा शान्त्यतीत कलात्मिका। गम्भीरा गगनान्तस्था गर्विता गानलोलुपा। कल्पना रहिता काष्ठा कान्ता कान्तार्धविग्रहा। कार्यकारण निर्मुक्ता कामकेळितरङ्गिता। कनत्कनकताटङ्का लीला विग्रहधारिणी। अजाक्षय विनिर्मुक्ता मुग्धा क्षिप्रप्रसादिनी। अन्तर्मुख समाराध्या बहिर्मुख सुदुर्लभा। त्रयी त्रिवर्ग निलया त्रिस्था त्रिपुरमालिनी। निरामया निरालम्बा स्वात्मा रामा सुधाकृतिः। संसार पङ्क निर्मग्न समुद्धरण पण्डिता। यज्ञप्रिया यज्ञकर्त्री यजमानस्वरूपिणी। धर्माधाराधनाध्यक्षा धनधान्य विवर्धिनी। विप्रप्रिया विप्ररूपा विश्वभ्रमणकारिणी। विश्वग्रासा विद्रुमाभा वैष्णवी विष्णुरूपिणी। अयो निर्योनि निलया कूटस्था कुलरूपिणी। वीरगोष्ठिप्रिया वीरा नैष्कर्म्यानादरूपिणी। विज्ञानकलना कल्या विदग्धा बैन्दवासना। तत्त्वाधिका तत्त्वमयी तत्त्वमर्धस्वरूपिणी। सामगानप्रिया सौम्या सदा शिवकुटुम्बिनी। सव्यापसव्यमार्गस्था सर्वापद्विनिवारिणी। स्वस्था स्वभाव मधुरा धीरा धीर समर्चिता। चैतन्यार्घ्य समाराध्या चैतन्य कुसुम प्रिया। सदोदिता सदा तुष्टा तरुणादित्य पाटला। दक्षिणा दक्षिणाराध्या दरस्मेर मुखाम्बुजा। कौलिनी केवला नर्घ कैवल्य पददायिनी। स्तोत्रप्रिया स्तुतिमती श्रुति संस्तुत वैभवा। मनस्विनी मानवती महेशी मङ्गलाकृतिः। विश्वमाता जगद्धात्री विशालाक्षी विरागिणी। प्रगल्भा परमोदारा परामोदा मनोमयी। व्योमकेशी विमानस्था वज्रिणी वामकेश्वरी। पञ्चयज्ञप्रिया पञ्चप्रेतमञ्चाधिशायिनी।